मान्य सर्वेभ्यः नमस्कारः। मङ्गलाचरणं कुर्मः। ॐ यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीराः सर्षिये चामृताय च। मान्यः, वयम् अमरकोशः इत्याख्यस्य ग्रन्थस्य स्वाध्यायं कुर्वन्तः स्मः। अस्माकं क्रमे अस्य अमरकोशग्रन्थस्य तत्र सप्तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे वयं यद्यत् पठितवन्तः तत् एकवारं संस्मृत्य अग्रे गच्छामः। आम्, सप्तमे पाठे तावत् तत्र देववाचकाः ये शब्दाः अथवा देवपर्यायाः ये शब्दाः सन्ति तेषु केचन शब्दाः अस्माभिः पठिताः। तत्र आदितेय इति शब्दः, दिविषद् इति शब्दः, लेख इति शब्दः, अदिति, नन्दनः इति शब्दः, आदित्यशब्दः, ऋभु इति शब्दः उकारान्तः, अस्वप्न इति अकारान्तः शब्दः। एते शब्दाः अ, सोपपत्तिकाः अथवा व्युत्पत्तिसहिताः अस्माभिः गते पाठे विचारिताः। अ, तत्र अष्टमस्य श्लोकस्य मध्ये अमर्त्य इति शब्दः, अमृतान्धस् इति च शब्दः इत्यनयोः द्वयोः शब्दयोः चिन्तनम् अवशिष्यते। तच्चिन्तनं वयम् अधुना करिष्यामः। एवञ्च अस्माकं क्रमे अष्टमस्य पाठस्यापि आरम्भः भवति। आम्, तत्र अहम् एकं फलकं दर्शयामि। इदं मन्ये एतद् भवद्भिः दृश्यमानं स्यात् इति। अमर्त्य बहुवचनत्वेन उक्तम्, अमर्त्याः इति। देववाचकस्य अमर्त्य इति शब्दस्य यद्यपि अर्थः तु देवः, परन्तु देवः इति अर्थः कथं, का व्युत्पत्तिः, तद्विचारणीयं। पश्यन्तु, आदौ मर्त्यशब्दविषये उच्यते। मर्त्याः के तदुच्यते। ततः परं ये न मर्त्याः ते अमर्त्याः भवन्ति इति अर्थः स्वयमेव सिद्धः भवति। म्रियन्ते अस्मिन् इति मर्तो भूः। मर्त शब्दः आदौ साध्यमानः अस्ति। मर्त शब्दद्वारा एव अमर्त्य शब्दस्यापि सिद्धिः तत्र भविष्यति। आम्, तर्हि म्रियन्ते अर्थात् मरणं प्राप्नुवन्ति यस्मिन्, सः मर्तः भवति, सः भूलोकः, यस्मिन् लोके वयं स्मः। अस्माकं शरीरम् अत्र जन्म प्राप्नोति, मरणं च प्राप्नोति। अतः अयं लोकः मर्तलोकः। कथं मर्तशब्दः सिद्धः भवति इति चेत् एकः धातुः अस्ति मृङ् प्राणत्यागे, तस्य मृ इति अवशिष्यते। मृ इति धातोः तत्र हसि मृ गृण्वामिदमि इदमि लूपूधुर्विभ्यः तन्, एतद् उणादिसूत्रमेकं भवति। हस् मृ इत्यादयः अत्र धातवः पठिताः भवन्ति। एतेभ्यः धातुभ्यः तन् इति प्रत्ययः भवति। तर्हि मृ त इति अवस्थायां
सार्वधातुकार्धधातुकयोः इति एकेन सूत्रेण मृ इत्यत्र विद्यमानस्य ऋवर्णस्य गुणः भवति। पुरन्दपरः इति सूत्रसाहाय्येन सः गुणः अर् इति रूपेण श्रूयते। अतः मर्ता मर्ता इति शब्दः सिद्धः भवति। मर्तः एतत् पश्यतु। तदनन्तरं तत्र भवाः नाम मर्तलोके ये भवन्ति तत्र भवाः अपि उपचारान् मर्ताः एव भवन्ति। नाम मर्ते ये भवाः ते भवाः नाम ये भवन्ति मर्तलोके ये भवन्ति ते अपि मर्ताः एव भवन्ति। उपचारः उपचारः नाम लक्षणया क्षन्तव्य लक्षणया मर्ताः एव नाम मर्तः एव आ, मर्तलोके ये भवन्ति ते अपि मर्ताः एव लक्षणया एषः प्रयोगः उपचारः नाम लक्षणया एषः प्रयोगः भवति। हम्म? लक्षणा अलङ्कारशास्त्रे चर्च्यते। यथा यष्टयः प्रविशन्ति यष्टिः नाम दण्डविशेषः अतो दण्डाः प्रविशन्ति इति वा उच्यते यदि तर्हि यष्टिः न प्रविशति खलु गृहे यष्टिः स्वयं प्रवेशम् अर्हति वा न खलु। तर्हि यष्टयः प्रविशन्ति नाम तत्र लाक्षणिकः अर्थः भवति यष्टिः येन गृहीता अस्ति हस्ते यैः गृहीता अस्ति हस्ते तादृशाः वृद्धाः प्रविशन्ति इति अर्थः। एवमेव लक्षणया मर्तलोके ये भवन्ति ते एव मर्ताः ते अपि मर्ताः भवन्ति लोकः अपि मर्तः अस्ति एषः अस्मिन् लोके ये भवन्ति ते अपि मर्ताः भवन्ति इति भावः। समीचीनं। ततश्च नाम यदा मर्तशब्दः सिद्धः ततः वार्तिकं नवसूरमर्तयविष्ठेभ्यो यत् अष्टाध्याय्याम् अत्र सूत्रे पञ्चमाध्यायस्य चतुर्थपादस्य षट्त्रिंशे सूत्रे गत्वा सूत्रं प्रति गत्वा एतद् वार्तिकं द्रष्टुं शक्यते नवसूरमर्तयविष्ठेभ्यो यत् इति स्वार्थे यत् पश्यन्तु अत्र मर्त शब्दः अपि वार्तिके पठितः अस्ति खलु मर्त इति। अतः वार्तिके परिगणिताः सन्ति ये शब्दाः तेषु एकः मर्तशब्दोऽपि अस्ति अतः अस्मात् स्वार्थे यत् इति प्रत्ययः भवति। स्वार्थः नाम कः स्वस्य अर्थः स्वार्थः स्वशब्दवाच्यः अत्र कः अस्ति स्वशब्दवाच्यः अत्र मर्तशब्दः अस्ति। नाम स्वार्थे इति पदे स्वशब्देन प्रकृते किं ग्राह्यं प्रकृते स्वशब्देन मर्त इति शब्दः ग्राह्यः तस्य यः अर्थः स एव अर्थः तस्मिन्नेव अर्थे पुनः यत् प्रत्ययः भवति। अर्थात् मर्तः यः मर्तलोके भवति यः कोऽपि प्राणिविशेषः जनः सः मर्तः भवति मर्त्यः अपि मर्तः एव भवति। मर्तशब्दात् यत् इति प्रत्ययः क्रियते इत्युक्तं खलु स्वार्थे। तर्हि य मर्त य इति अवस्थायां मर्त इत्यत्र तकारोत्तरवर्ती यः अस्ति अकारः तस्य लोपः भवति यस्येति च इत्यनेन सूत्रेण। अतः मर्त् य मर्त्य तस्य बहुवचने मर्त्याः कोऽर्थः मर्ताः इत्येव अर्थः। अर्थात् मर्तलोके ये भवन्ति जनाः ते मर्त्याः मरणधर्माणः इत्यर्थः। अग्रे कथयति तद्भिन्नाः यदा मर्त्यशब्दः सिद्धः ततः न मर्त्याः अमर्त्याः नाम मर्त्येभ्यः भिन्नाः सन्ति एते एते के एते देवाः येषां पर्याय शब्दं वयम् अधुना पठन्तः स्मः ते इत्यर्थः। समीचीनम्। एवम् अमर्त्य शब्द विषये अस्माभिः स्पष्टता करणीया। अग्रे पश्यामः।
अत्र पश्यन्तु, अमृतान्धसः इति बहुवचने अस्ति। अमर्त्याः एतदपि बहुवचने अस्ति इत्युक्तम्। अतः तत्र अमर्त्यः, अमर्त्यौ, अमर्त्याः एवं रूपाणि भवन्ति। अमृतान्धसः एतद् बहुवचने अस्ति यदि, तर्हि अत्र मूलशब्दः यः भवति सः भवति अमृतान्धस्। कः भवति? अमृतान्धस् इति। तर्हि कथं रूपाणि भवन्ति? अमृतान्धाः, अमृतान्धसौ, अमृतान्धसः। एवं सकारान्तस्य अस्य एवं रीत्या अत्र रूपाणि अवगन्तव्यानि मान्यः। सम्यक्। ततः पश्यन्तु व्याख्याता किं कथयति। अमृतम् अन्धः अर्थात अन्नं येषां ते, अमृतम् एव अन्धं भवति तेषाम्। अन्धं नाम अन्नम्। अमृतं न मृतम् अमृतम्, अथवा अविद्यमानं मृतं यस्य तत् अमृतं, तादृशपदार्थविशेषः अमृतः भवति। समीचीनम्। अत्र मृत् इति धातोः क्षम्यतां, मृत् इति शब्दे स एव धातुः भवति मृङ् प्राणत्यागः। ततः क्तप्रत्यये कृत्वा क्तप्रत्यये सति मृतशब्दः सिद्धः भवति। न मृतम् अमृतम्, तादृशपदार्थविशेषः यद् भुक्त्वा मरणं न जायते, अमृतं तद् भवति। पौराणिककथायां तु समुद्रमन्थनवेलायाम् उद्बुहुतेषु विविधेषु रत्नेषु अमृतमपि एकम् अन्यतमं भवति। अतः तत् अमृतमेव अन्धः वर्तते येषाम्। इदानीम् अत्र एकः शब्दः भवति, अन्धशब्दः अकारान्तः, सः शब्दः नास्ति अत्र। अन्धस् इति सकारान्तः शब्दः अस्ति, यथा मनस् इति शब्दः भवति खलु, तद्वत् अन्धः, अन्धसि, अन्धांसि एवं रूपाणि भवन्ति। अन्ध इति धातोः औणादिकम् असुन् प्रत्ययं कृत्वा अन्धस् इति शब्दः सिद्धः भवति। अग्रे अमरकोशे एव वयम् अन्न पर्याय पदेषु अन्धस् इति पदमपि पठिष्यामः। अतः अमृतमेव अन्धस् नाम अन्नं, भक्षणीय पदार्थः। अन्नं नाम भक्षणीय पदार्थः। अन्नशब्दः तण्डुलस्य परिपाकं कृत्वा यः खाद्यविशेषः सिद्धः भवति, यस्य नामान्तरम् ओदनः इति भवति, तदपि अन्नपदवाच्यतां भजते। नाम तदर्थमपि अन्नमिति उपयुज्यते, परन्तु ओदनार्थे एव अन्नशब्दः अस्ति इति नास्ति। विविध नाम शाकाहारक्षेत्रे विविध धान्यवाचकपदम् अन्नम् अपि भवति। गोधूमः अपि अन्नं भवितुम् अर्हति, तण्डुलः अपि अन्नं भवितुम् अर्हति, मुद्गः, माषः इत्यादीनि धान्यानि अपि अन्नपदवाच्यानि भवन्ति। किञ्च विशेषेण तण्डुलात् विक्लित्तिं प्राप्य ओदनरूपः भक्षणीयपदार्थविशेषः यः सिद्धः भवति, तदर्थे अपि अन्नशब्दः प्रयुज्यते। अतः एतद् अमृतमेव येषाम् अन्धः वर्तते, ते अमृतान्। अमृत धनम् अन्धस्, सवर्णदीर्घं कुर्मः, अमृतान्धस् इति शब्दः सिद्धः भवति। बहुव्रीहिः अस्ति। अथ अन्यपदार्थप्रधानत्वात् अत्र देव शब्दस्य लिङ्गं गृहीतं भवति। यथा पीतम् अम्बरं यस्य सः पीताम्बरः, एवमेव अमृतम् अन्धः येषाम् अथवा यस्य सः ते अमृतान्धसः। एकः चेत् अमृतान्धाः, द्वौ चेत् अमृतान्धसौ, बहवः चेत् अमृतान्धसः एवं रूपाणि भवन्ति मान्यः। एवं तर्हि अमृतान्धस् इति शब्दविषये अपि अस्माभिः दृष्टम्। अग्रिमं नाम पश्यन्तु,
बहिर्मुखाः इति उच्यते। पश्यामः, अत्रापि बहुव्रीहिपरतयैव विग्रहः क्रियमाणः अस्ति। बर्हि, क्षन्तव्य, मया बहिर् इति उक्तं चेत् अशुद्धम् उच्चारणं कृतं। बर्हि, बहिः न बर्हि। बर्हिः, बर्हिः कः भवति? बर्हिः भवति अग्निः। सम्यक्। बर्हिः अग्निः, बर्हि अर्थात् अग्निः मुखं येषां, ते बर्हिमुखाः भवन्ति। अत्र बर्हिमुख शब्दे बहुव्रीहि समासः अस्ति। पदद्वयेन एतस्य समासस्य निर्माणं जातम् अस्ति। एकं पदम् अत्र वर्तते बर्हि इति। बर्हि इति शब्दः यद्यपि अग्रे आगमिष्यति, तथापि बर्ह् इति धातुः भवति। तस्मात् धातोः औणादिकम् इन् प्रत्ययं कृत्वा बर्हि शब्दः सिद्धः भवति। बर्ह् इ बर्हि, अग्निः इति तस्य अर्थः भवति। मुखशब्दः भवति। मुखशब्दे वस्तुतः यः धातुः भवति सः भवति खन्, खनु अवधारणे। खन् इति धातोः तत्र औणादिकमेकं सूत्रमेव अस्ति, डित्खनेर्मुट् चोदात्तः इति। नाम तत्र खन् धातोः अच् प्रत्ययः भवति। खन् अच् इति स्थितिः जायते। अस्य व्युत्पत्तिं कथयनस्य मुखशब्दस्य बर्हि शब्दस्य उक्ता। हम्म? तर्हि अत्र खन धातोः अच् प्रत्ययः भवति। का स्थितिः जाता? खन् अचः अवशिष्यते। तेनैव ऊणादिसूत्रेण भवति। यद् ऊणादिसूत्रं मया अधुना उक्तं किं, डित् खनेर् मुट् चोदात्तः, पञ्चमस्य पादस्य 20तमं सूत्रं भवति तत्र। कुत्र? उणादिषु। यद्यपि मुखशब्दः स्वातन्त्र्येण यदा अग्रे चर्चिष्यते अमरकोशे, तत्रापि व्युत्पत्तिः विचार्यिष्यते। सामान्यतया अधुना विचारयन्नस्मि। तर्हि खन् अच्, अच् च डित् भवति। डित्तु सामर्थ्यात् टेः अनेन सूत्रेण खन् इति धातौ यः अन् इति टिभागः भवति तस्य लोपः क्रियते। तर्हि खन् धातोः अन् निर्गतः चेत् किम् अवशिष्टं? ख, ख ख। अपि च धातोः अत्र मुट् आगमः अपि क्रियते। मुटः टकारस्य इति संज्ञा भवति, मु तथैव अवशिष्यते। स च ख एतस्मात् पूर्वमागत्य तिष्ठति आद्यन्तौ टकितौ इति परिभाषा बलात्। अतः मु ख अ मुख, मुखम् इति रूपं सिद्धं भवति। अतः बर्हिः अग्निः अर्थात् अग्निः मुखम् अस्ति येषां, ते बर्हिमुखाः भवन्ति। बर्हिमुखः, बर्हिमुखौ, बर्हिमुखाः, एवं रीत्या तत्र रूपाणि अस्माभिः अवगन्तव्यानि। समीचीनम्। अग्रिमः शब्दः कः? पश्यन्तु, क्रतुभुजः। अत्र पश्यन्तु। तर्हि अत्र मूलशब्दः क्रतुभुज् इति भवति, जकारान्तः। सम्यक्। क्रतुभुक्, क्रतुभुग्, एतद् रूपद्वयं प्रथमाविभक्तेः एकवचने भवति। अपि च तत्र द्विवचने क्रतुभुजौ, बहुवचने च क्रतुभुजः, एवं रूपाणि भवन्ति। सम्यक्। क्रतुष्, पश्यन्तु, क्रतून् क्रतुषु वा भुञ्जते। क्रतुः कः भवति? यज्ञः। समीचीनम्। अतः यज्ञानां भोगं कुर्वन्ति ये, यज्ञानि, यज्ञं खादन्ति ये, तेऽपि देवताः भवन्ति, क्रतुभुजः। अथवा यज्ञेषु उपस्थिताः सन्तः, क्रतुषु इत्यपि उक्तम्, यज्ञेषु उपस्थिताः सन्तः यज्ञे समर्पितान् पदार्थान् तिलगुडयवादि मिश्रित क्षन्तव्यं, मिश्रितं हविर्द्रव्यम् अथवा चरुपदार्थं ये भुञ्जते ते क्रतुभुजः भवन्ति। अतः क्रतु इति उपपदे भुजपालनाभ्यवहारयोः, पालनं नाम रक्षणम्, अभ्यवहारः नाम खादनं, भक्षणम्।
अतः भुज धातु अत्र क्विप् प्रत्ययः भवति कर्तृर्थे क्विप् सर्वलोपः सर्वलोपी प्रत्ययः भवति अस्य किमपि नावशिष्यते पकारस्य इति संज्ञा ककारस्य इति संज्ञा वकारस्य वेरपृक्तस्य इत्यनेन लोपः अतः क्रतु भुज् तावदेव प्रथमविभक्ते एकवचने क्रतु भुज् नाम तत्र कुत्वं जष्ट्वादिकं विकल्पेन चर्त्वं कृत्वा क्रतुभुज् क्रतुभुक् इति रूपद्वयं भवति द्विवचने क्रतुभुजौ बहुवचने क्रतुभुजः इति रूपं भवति यद्रूपं अमरकोशस्य मूलश्लोके प्रदत्तं वर्तते क्रतुशब्दस्य यद्यपि अग्रे क्रतुशब्दः आगमिष्यति सामान्यतया व्युत्पत्तिं कथयामि क्रियते इति क्रतुः इति व्युत्पत्तिः उच्यते कोशेषु कृ धातोः क्तु प्रत्ययः अत्र भवति क्तु इति कृ धातोः क्तु प्रत्यये सति क्रतुः इति रूपं सिद्ध्यति कृ क्तु क्तु एतस्य क्तु इति कित् अस्ति तस्य तु अवशिष्यते कृ तु ततः हा प्रकृते ऋ इति धातोः स्थाने र इति आदेशः भवति क्रतु क्रतु अचिररितः इत्यादीनि सूत्राणि सन्ति तदर्थं क्रतु इति रूपं सिद्धं भवति सम्यक् अतः सामान्यतया अत्र एषा व्युत्पत्तिः प्रधाना भवति यत् क्रतुषु अथवा क्रतून् ये भुञ्जते ते क्रतुभुजः देवताः भवन्ति इति भावः अधुना अग्रिमं शब्दं पश्यामः पश्यन्तु गीर्वाणाः अत्र पाठभेदः अपि अस्ति गीर्बाणाः प फ ब पवर्ग तृतीयः अपि अस्ति अत्र तु यद्यपि अन्तस्थवर्णः एव प्रयुक्तः वकारः वाणी एतस्य वकारः प्रयुक्तः परन्तु तत्र पाठभेदः अपि अस्ति गीर्बाणा इत्यपि श्रूयते अतः व्याख्यात्रा उभयथापि अत्र व्युत्पत्तिरुच्यमाना अस्ति अतः पश्यन्तु कथं कथयति सः अग्रे गीरेव गीः नाम वाणी समीचीनं सा वाणी एव निग्रहानुग्रहसमर्था या वाणी निग्रहं कर्तुं समर्था अस्ति अपि च अनुग्रहं नाम कस्यचित् उपरि अनुकम्पाविशेषं कर्तुं समर्था भवति तादृशी गीः एव बाणः अर्थात् अस्त्रं शस्त्रविशेषः अस्त्रविशेषः येषाम् अथ किमपि नास्ति गीर् बाण गीर्बाण बहुव्रीहि भवति गीर्बाणशब्दः सिद्धः भवति गीः एव बाणः येषां ते गीर्बाणाः भवन्ति अतः पवर्ग पवर्ग तृतीयः यत्र श्रूयमाणः अस्ति बकारः गीर्बाणशब्दे तत्र एवं रीत्यापि व्युत्पत्तिः कथयितुं शक्यते समीचीनम् गृ धातुः भवति गृ निगरणे गृ धातोः पिप् प्रत्यये सति गिर् शब्दः सिद्धः भवति गीः इत्यत्र मूलशब्दः कः गिर् इति भवति तदा हलिच इत्यनेन तत्र दीर्घः भवति गीर् इति जायते गीर् बाण समासादिषु अपि च अत्र यत्र पवर्ग तृतीयः श्रूयमाणः अस्ति तत्र बाणशब्दः व्युत्पादनीयः भवति समीचीनम् तत्र वण वण धातु अपि भवति भवयोरभेदः उच्यते अपि च तत्र अच् प्रत्ययं आम् अच् प्रत्ययं घञ् प्रत्ययं कृत्वा बाण इति शब्दस्य अपि सिद्धिः कर्तुं शक्यते बाणशब्दस्य प्रसिद्धार्थः भवद्भिः ज्ञायेत एव यत् तत्र शरः अस्त्रं यत् श्रीरामः त्यजति खलु तथा बाण इति धातुः अपि श्रूयते बाण धातोः अच् प्रत्ययः इति शब्दकल्पद्रुमकारः अपि कथयति इति तु बकार पवर्ग तृतीयपक्षे व्युत्पत्तिः कथिता इदानीम् अग्रे पश्यन्तु दन्त्योष्ठ्यपाठे वकारस्य दन्तोष्ठम् इति उच्यते खलु अर्थात् यः पाठः अत्र कृतः अस्ति पश्यन्तु गीर्वाणा इति पाठः कृतः अस्ति खलु एतादृशे पाठे तु तत्र
अन्यथा व्युत्पत्तिः नाम अन्येन प्रकारेण अस्माभिः अत्र व्युत्पत्तिः करणीया भवति। सा व्युत्पत्तिः कथं कथयति? गिरं वन्वते स्तुतिप्रियत्वात्। हम्म? वनुते वन्वाते वन्वते बहुवचने अस्ति। नाम गिरं याचन्ते नाम गिरः याचनां कुर्वन्ति कुतः? स्तुतिप्रियत्वात् नाम स्तुतिरूपिणी स्तुतिरूपिणी या वाणी अस्ति। स्तुतिः क्रियते यया वाचा। स्तुतिः क्रियते येन शब्देन। एवं खलु? तादृश स्तुतिशब्दं ये इच्छन्ति, तादृशस्तुतिशब्दः येषां प्रियः अस्ति। वन्वते इत्यत्र वनु याचने इति धातुः अस्ति। अतः गिर उपपदे सति वन धातोः कर्मण्यण इत्यनेन अण् प्रत्ययः भवति। यथा कुम्भं करोति इति कुम्भकारः इति प्रयोगः भवद्भिः श्रुतः स्यात्। कुम्भम् इति कर्मणि उपपदे सति कृ धातोः अण् प्रत्ययः भवति। ऋ एतस्य अचोण्यणिति इत्यनेन आर् इति वृद्धिः भवति, कुम्भकार इति शब्दः सिद्धः भवति। तद्वत् प्रकृते अपि गिरम् इति कर्मणि उपपदे सति नाम गिर इति शब्दपूर्वकत्वात् वन धातुः याचनार्थकः यः वन धातुः अस्ति तस्मात् अण् प्रत्ययः भवति। अतः गिर वन अणणित् अस्ति, अतः अत उपधायाः इत्यनेन आदिवृद्धिः भवति। गिर्वान् पुनः एकं सूत्रमस्ति पूर्वपदात् संज्ञायामगः। यदा णत्वं कर्तुं रेफषकारयोः मध्ये एकं यत्किमपि निमित्तं पूर्वपदे भवति। प्रकृतपूर्वपदं किमस्ति? गिर्। पूर्वपदे रेफः भवति तदा उत्तरपदे विद्यमानस्य नकारस्य णत्वं भवति। उत्तरपदं प्रकृते अस्ति वान, यः अधुना अस्माभिः वनधातोः अण् प्रत्ययं कृत्वा साधितः यः शब्दः अथवा यत् पदम्। अतः गिर्वाण पुनः हलिच इति गिर् एतस्य इकारस्य दीर्घः भवति गीर्वाण, ततः नकारस्य णत्वं भवति गीर्वाण इति शब्दः सिद्धः भवति। एवं पवर्ग तृतीयत्वेन गीर्बाण इति अपि व्युत्पत्तिः कृता। गिरः गीः एव बाणः येषाम्। अपि च गिरः वन्वते नाम याचन्ते, स्तुतिम् इच्छन्ति, ते स्तुतिप्रियाः भवन्ति। के? देवाः। अस्माकं कोऽपि स्तुतिं कुर्यात् तदा वयं तस्य स्तुतिं श्रुत्वा तस्य कृते वरदानम् अथवा किमपि तस्य क्षेमं कल्याणम् आरोग्यादिकं कुर्मः। तथा तादृशाः ते भवन्ति। अतः ते गीर्वाणाः अपि भवन्ति, गीर्बाणाः भवन्ति अर्थान्तरे। अर्थः देवः एव, व्युत्पत्तिगतः अर्थभेदः तावदेव, अन्यत् किमपि। सम्यक्। अग्रे पश्यन्तु। दानवारयः अत्र पश्यन्तु श्लोके गीर्वाणा दानवारयः इति अस्ति। तस्य सामान्यतया अत्र पश्यन्तु षष्ठी तत्पुरुषपरतया विग्रहः उक्तः अस्ति। कः विग्रहः? दानवानाम् अरयः। समीचीनम्। दानवः नाम राक्षसः। तर्हि दानवशब्दः कथं सिद्ध्यति? यद्यपि अग्रे आगमिष्यति, सामान्यतया वदामि। तनुः काचित् दक्षकन्या, तस्याः अपत्यम् इति विग्रहः दृश्यते अथवा अग्रे पठिष्यते अस्माभिः। धनुशब्दात् तस्यापत्यम् इत्यनेन सूत्रेण तस्यापत्यार्थे अण् प्रत्ययः भवति, नाम धनोः अपत्यम् इत्यर्थे। हाँ, तर्हि धनुः प्रायः दक्षकन्या न कश्चन अस्ति असुरविशेषः, अथवा धनुः कः इति द्रष्टव्यम्। एकक्षणं कोशे पश्यामि। धनुः न न न काश्यपपत्नी, सत्यं मया सम्यगेव उक्तं, स्त्रीलिङ्गे एव भवति। शब्दकल्पद्रुमं भवन्तः पश्यन्ति चेत् तत्र कश्यपस्य पत्नी धनुः आसीत्।
सा दक्षकन्या दानवमाता च सम्यक्। धनुः दक्षस्य कन्या दानवानां च माता भवति, अतः सम्यगेव विग्रहः आरब्धः। उत्तमं। धनोः अपत्यं, तर्हि धनुशब्दात् अपत्यार्थे अण् प्रत्ययः जातः। धनु अण्, तद्धितेष्वचामादेः इत्यनेन आदिवृद्धिः भवति। दकारोत्तरवर्तिनः अकारस्य स्थाने आकारः जायते। दानु अ और गुणः इत्यनेन नु इत्यत्र विद्यमानस्य ओकारस्य उकारस्य गुणः भवति। दानो अ, एचो यवायवः इत्यनेन अवादेशः भवति। दानव अ दानवा, तेषां दानवानाम् अरयः। समीचीनम्। अरिः नाम शत्रुः। ऋ गतौ इति धातोः औणादिकम् इन् प्रत्ययं कृत्वा अरिशब्दः सिद्धः भवति। इन् एतस्य इ अवशिष्यते। ऋ इ सार्वधातुकारधातुके इत्यनेन गुणः भवति। ऋ स्थाने अर् भवति उरण्डपर इति साहाय्येन। अर् इ अरि, दानव अरि, सवर्णदीर्घः भवति। दानवारि। षष्ठी समासस्तु अस्ति एव, अतः दानवानाम् अरयः, दानवारयः देवताः भवन्ति। ऐतिह्यमपि प्रसिद्धम् अस्ति। देवासुरसङ्ग्रामः इत्युच्यते। तर्हि सङ्ग्रामः कयोः मध्ये भवति? सङ्ग्रामः तु द्वयोः, विरुद्धमनस्कयोः मध्ये भवति। अतः देवपक्षः एकः, तेषां विपरीतपक्षः असुरपक्षः, अतः तेषाम् असुराणाम् एते अरयः भवन्ति, शत्रवः भवन्ति इत्यर्थः। हम्म। हम्म। अग्रिमं शब्दं पश्यन्तु। वृन्दारकाः, ततः दैवतानि पुंसि वा देवताः स्त्रियम् इत्यपि पश्यामः। वृन्दारकशब्दं पश्यामः। पश्यन्तु, सर्वं पाणिनीयं भवति शब्दशास्त्रं। शब्दस्य अर्थः पाणिनीयव्याकरणं विना कष्टायते ज्ञातुं। तर्हि पश्यन्तु, प्रशस्तं वृन्दं येषां, वृन्दं नाम समूहः। समीचीनं। प्रशस्तं नाम प्रशंसा प्राप्तं, ख्याति प्राप्तं। वृन्दं भवति एतेषां वृन्दः, येषां ते प्रशस्त, ते किं के भवन्ति? वृन्दारकाः भवन्ति। तर्हि कथं सिद्ध्यति? वृन्द इति शब्दात् एकं सूत्रमस्ति पाणिनीयं, न वार्तिकमस्ति, सूत्रे पठितं वार्तिकमस्ति, शृङ्गवृन्दाभ्यामारकन् इति। शृङ्गशब्दात् वृन्दशब्दात् च आरकन् इति प्रत्ययः भवति। अतः वृन्द आरकन्, आरकन् एतस्य आरक इति अवशिष्यते। अतः वृन्द आरक, यस्य इति इत्यनेन दकारोत्तरवर्तिनः कारस्य लोपः भवति। वृन्दारक विभक्तिकार्ये कृते वृन्दारकः इति प्रयोगः सिद्धः भवति। तर्हि अत्र तदेव प्रशस्तार्थे प्रशंसार्थे एषः आरकन् प्रत्ययः भवति। वृन्दः नाम समूहं। तर्हि प्रशस्तं वृन्दं, तादृशं वृन्दं येषां वर्तते, अस्मिन् अर्थे वृन्दशब्दात् आरकनं प्रति वृन्दारकशब्दः सिद्धः भवति, देवता इति अर्थः भवति। शृङ्गशब्दात् शृङ्गारक इति शब्दः भवति, तस्य भिन्नः अर्थः। अत्र तु देवप्रसङ्गः, वृन्दारकः। समीचीनम्। एतद् वृन्दारकशब्दे अग्रे वृन्दशब्दं पश्यामश्चेत् तत्र तु वृञ इति धातुः भवति। अब्दादयश्च इति एकम् उणादिसूत्रं भवति। तेन सूत्रेण एषः वृन्दशब्दः निपात्यते। केचन शब्दाः निपातनेनापि सिद्धाः भवन्ति। पाणिनीयशास्त्रे निपातनमपि एकः प्रकारः अस्ति। शब्दाः, सिद्धाः शब्दाः सूत्रमाध्यमेन पठ्यन्ते, तावदेव। सिद्धाः शब्दाः नाम रेडिमेड् वस्त्राणि यथा वयं स्वीकुर्मः आपणे स्वीकृत्य, किमपि न, धनं दातव्यं, वस्त्रं स्वीकरणीयं, सिद्धम् अस्ति वस्त्रं, तावदेव। व्युत्पादिताः शब्दाः तु रेडिमेड् न भवन्ति। ते तु यथा वयम् आपणं गच्छामः, वस्त्रं स्वीकुर्मः, शौचिकाय दद्मः, पुनः शरीरस्य मापनं दद्मः, तदनन्तरं सः 15 दिनेषु अथवा सप्ताहाभ्यन्तरे कदाचित् मासे वा निर्माय ददाति, सज्जीकृत्य ददाति, साधयित्वा ददाति। अतः व्युत्पादिताः शब्दाः तादृशाः भवन्ति। एतेषां तु सर्वं प्रकृतिः का, प्रत्ययः कः, कस्मिन् अर्थे कथम् इत्यादिकं सर्वं पाणिनि शास्त्रे दृष्ट्वा व्युत्पत्तिः चिन्तनीया भवति।
निपातनशब्दास्तु सिद्धप्रक्रियस्य निर्देशः निपातनम् इति लक्षणम् उच्यते व्याकरणशास्त्रे। सिद्धप्रक्रियस्य निर्देशः निपातनम्। अथ वृन्दशब्दः अपि अब्दादयश्च इति उणादिसूत्रेण निपात्यते। अस्तु, कस्मिन् अर्थे? समूहार्थे। अतः अधिका अत्र प्रकृतिः वा प्रत्ययो वा अधिकरूपेण न चिन्तनीयः। तावदेव। अग्रे पश्यन्तु। दैवतानि पुंसि वा। दैवतशब्दं साधयामः। सम्यक्। तर्हि पश्यन्तु। हा, देवशब्दात् स्वार्थे तल्। आदौ देवशब्दः साधनीयः, ततः पूर्वं देवशब्दः अपि साधनीयः। देवशब्दे दिव् इति धातुः भवति। दिवुक्रीडा विजिगीषा इत्यादिषु अर्थेषु अस्माभिः पूर्वम् एषः धातुः असकृत् चर्चितः खलु। अतः देव दिव्यतिथि देवः दिवशब्दात् नन्दिग्रहि पचादिभ्यः ल्युणिन्यचः अनेन सूत्रेण अच् प्रत्ययः कर्तृर्थे भवति। दिव अ पुगन्तलघुपदस्य चैतन्येन गुणः भवति। देव अ देवः इति प्रयोगः सिद्धः भवति। सम्यक्। ततः पश्यन्तु, देवशब्दः यदा सिद्धः तथा कथयति देवशब्दात् स्वार्थे तल्। स्वार्थे तल् प्रत्ययः भवति। देवात्तल् इत्येव सूत्रमस्ति। भवन्तः तत्र अष्टाध्याय्याम् एतत् सूत्रम् यदि पश्यन्ति 5, 4, 27 सप्तविंशं सूत्रं देवात्तल् देवशब्दात् स्वार्थे तल् प्रत्ययः भवति। समीचीनम्। ततः स्वार्थे प्रज्ञाद्यण् प्रज्ञादिभ्यश्च इति एकं सूत्रमस्ति अष्टाध्याय्याम्। प्रज्ञादिगणे देवता शब्दः पठितः भवति। अतः स्वार्थे नाम देवता शब्दस्य यः अर्थः तस्मिन्नेव अर्थे कश्चन भिन्नः अर्थः नास्ति। तस्मिन्नेव अर्थे अण् प्रत्ययः भवति। यथा अधुना स्वार्थे यत् प्रत्ययः मर्त्यशब्दे कृतः अस्माभिः तद्वदेव। तर्हि देवता अण् तद्धितेषु चामादे इत्यनेन आदिवृद्धिः भवति। एकारस्य ऐकारः जायते। दैवता अ यस्य इति चैतन्येन तकारोत्तरवर्तिनः आकारस्य लोपः भवति। दैवत अ दैवत। समीचीनम्। विशेषविधेः पुंस्त्वम् नाम उक्तं खलु। तत्र पश्यन्तु। दैवतानि पुंसि वा पुल्लिङ्गे विकल्पेन भवति नाम पुंस्त्वम् एतेषां विकल्पेन भवति नाम पक्षे नपुंसकता अपि भवति। नपुंसकता तु एतं शब्दं दृष्ट्वैव जानीयामः। यथा ज्ञानशब्दः नपुंसकलिङ्गे बहुवचने किं भवति तस्य रूपं ज्ञानानि। तर्हि दैवतानि इत्यनेन ज्ञातम् एतत्तु नपुंसकलिङ्गे अपि अस्ति देववाचकः शब्दः। पुंसि वा पुल्लिङ्गे अपि भवति। वा नाम अथवा नपुंसकलिङ्गे नपुंसकलिङ्गं तु दैवतानि इति रूपभेदेनैव ज्ञातं नपुंसकलिङ्गे अपि अस्ति। पुल्लिङ्गः तु तद्विशेष क्वचित् तद्विशेषविधेः इति उक्तं खलु पूर्वम्। अतः विशेषविधिद्वारा पुल्लिङ्गता अपि भवति। समीचीनम्। देवताः स्त्रियाम् इति अस्ति। तर्हि देवता इति शब्दस्य निर्माणे अत्र क्लेशः नास्ति। देवशब्दः साधितः। देवात्तल् इत्यनेन स्वार्थे तल् प्रत्ययः कृतः। स्त्रीलिङ्गता भवति इति कोशः तु पश्चात् वदति। आदौ लिङ्गानुशासने पाणिनेः लिङ्गानुशासनाख्यग्रन्थे एकं सूत्रमस्ति तलन्तं स्त्रियां। तल् प्रत्ययः यस्य अन्ते भवति सः शब्दः स्त्रीलिङ्गे भवति। परन्तु अमरकोशकारेणापि अत्र निर्देशः कृतः यत् तलन्तशब्दः स्त्रीलिङ्गे भवति इति भावः। अतः प्रकृते देवता शब्दात् अजाद्यतष्टाप् इत्यनेन टाप् प्रत्ययः भवति। देवता इति रूपं सिद्धं भवति इति अर्थः। समीचीनम्। एवञ्च एतावत् पर्यन्तम् अस्माभिः प्रसिद्धाः प्रसिद्धानि षड्विंशतिः नामानि देवतानां पठितानि मान्याः। अत्र 27 भवितुं नार्हन्ति इति नास्ति। 28 भवितुं नार्हन्ति इति नास्ति। 50 शतं सहस्रं वा न भवितुम् अर्हन्ति इत्यपि नास्ति। तद् कथं न भवति इति मया पूर्वमेव उक्तम्। यथा अत्र उक्तं खलु दानवारयः। अहम् अत्र वदामि दानरिपवः। एकः शब्दः इतोपि अधिकः जायते।
क्षन्तव्य दानवरिपवः इति दानवरिपुः इति वदामि, एकः शब्दः इतोपि अधिकः निर्मितः भवति। अहमत्र वदामि दानवशत्रुः, इतोपि एकः शब्दः सिद्धः भवति। अतः प्रसिद्धव्यवहारपरतया एते शब्दाः अत्र क्रोडीकृताः, नाम सङ्कलिताः। अन्येपि शब्दाः, पर्यायशब्दाः यथा यथं संस्कृतज्ञैः शक्याः कल्पयितुं तत्र निर्बन्धो नास्ति मान्यः। अद्यतनपाठः अत्रैव उपसंहर्तुकामः। भवतां यदि कोऽपि प्रश्नः तर्हि उपस्थापनीयः, अन्यथा मङ्गलमुखेन वयम् अद्यतनपाठम् उपसंहर्तिं नेष्यामः। किञ्च अग्रे गणदेवतानां तत्र नामानि अग्रिमे पाठे पठिष्यन्ते। तत्र अ, गण नाम देवतानां समूहः गणविशेषः भवति। एकैकस्य गणस्य एकमेकं नाम अस्ति। तादृशाः नवसङ्ख्याकाः गणाः भवन्ति। तान् गणान् वयम् अग्रिमे पाठे पठिष्यामः मान्यः। अतः भवत्प्रश्नः यदि कोऽपि वदन्तु, अन्यथा ओम् इत्युक्त्वा मङ्गलम्। अस्तु मान्यः। महोदय नमस्ते। हाँ जी, रजनीश जी। हाँ, महोदय गतवर्गे महोदय आदिति आदितेय इति शब्दः भवान् व्युत्पत्तिम् उक्तवान् आसीत् आमाम्। महोदय। तत्र महोदय मूलधातु डुदाई अस्ति, डुधाई अस्ति महोदय दो उक्तवान् डुदाई धारण पोषणयोः। तत्र द्विधा व्युत्पत्ति उक्ता। दा इति धातु अपि आसीत्, द्यो द्यो दो इति धातु द्यो इति धातु अपि आसीत्, अपि च दो अवखण्डने इति धातु अपि आसीत्। दो पुनः महोदय अत्र डुदाई अस्ति न महोदय, दाने न तु धारण पोषणे। कुत्र? महोदय अदिति हम्म। नै इति उपपद अस्ति चेत् हाँ, मूल धातु डू दाएं अस्ति न महोदय, डू दाई डुदाय दाने। पोषणयोः। आम् आम्। डू दाई दाने। डुदाय, सॉरी सॉरी, हाँ, डुधाय तत्तु धाय अस्ति धारणपोषणार्थकः। एषः डुदाय दाने, सत्यं, दानार्थकः। दानार्थं न महोदय। आम्। अस्तु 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 महोदय। महोदय दिति इति का अर्थः? यः ददाति इति दिति। न ददाति, अत्र पश्यतु। न ददाति इति अदिति। हाँ, दिति इति किं ददाति इत्यपि अर्थः भवितुमर्हति। ददाति इति हाँ, महोदय। यः दिति प्रत्यय कृत् प्रत्यय अस्ति या दिति अथवा प्रत्ययः कृत् उणादि प्रत्ययः, सत्यं। कृत् प्रत्यय। धातोः यः कोऽपि प्रत्ययः भवति सः कृत् प्रत्ययः एव भवति। सत्। अस्तु अस्तु अष्टादश तिङः विहाय कृद तिङ् इत्युच्यते खलु। अस्तु अस्तु तान् विहाय तिप्तस् झि सिप्तस् इत्यादीन् विहाय अन्ये सर्वेपि प्रत्ययाः धातोः भवन्ति ते कृत् प्रत्ययाः। महोदय अद्यतन पाठे अपि भवान् एकः शब्दः उक्तवान् महोदय, एकं शब्दं। परकत्वम्। हा? परकत्वम् महोदय, परक इति शब्दः यदा कदा श्रूयते तस्य को अर्थः महोदय? प्रयोगः यथा। बोधपरक परक अस्ति, परकत्वम् अस्ति। हाँ हाँ, बोधः। हाँ, वदामि वदामि वदामि। धन्यवादः बोधः महोदय। परः, यथा एषः शब्दः बोधपरकः अस्ति इति यदि वदामि, तर्हि बोधः परः यस्य सः बोधपरकः, अथवा बोधः परः येन सः बोधपरकः। परशब्दः बहुषु अर्थेषु प्रयुज्यते। परशब्दः राइट साइड इत्यस्मिन् अर्थे अपि उच्यते, अग्रे अस्मिन् अर्थेपि उच्यते, पूर्व एतस्य विपरीतवाचकः अपि परशब्दः अस्ति। अपि च परशब्दः निश्चयार्थवाचकः अपि अस्ति महोदय। अतः अस्तु महोदय। बोधः परः येन, नाम बोधः निश्चितः अस्ति येन, तादृशः बोधः परः भवति। ततः स्वार्थे कप् प्रत्ययः भवति। तदर्थं स्वार्थकम्। अस्तु कप् महोदय। प्रत्ययः भवति। शेषाद् विभाषा इति सूत्रं द्रष्टव्यं समासान्तप्रत्ययेषु, अस्तु महोदय। समासान्तसूत्रेषु। अस्तु महोदय। महोदय महोदय किञ्चित् भिन्न अत्र विषयः अस्ति महोदय। एकं परिभाषा अस्ति महोदय, यस्मिन् विधिस्तद् आदौ अल् ग्रहणे। आम्। महोदय तत्र एवं लिखितं महोदय, अल् गृह्यते येन तद् अल् ग्रहणं करणे ल्योट् सा च बोधकपरा। सः च बोधकपरा। बोधकपरः।
हम्म। आम् आम् महोदय। अल् बोधके इत्यर्थः। हाँ, क्वचित् तदर्थमेव महोदय क्वचित् मनसि मम व्याख्यायां मनसि। पठितं वा? आम् महोदय, तत्र दत्तं महोदय, इंटरनेट तदेव अपि। सः च बोधक अल्बोधकपरः तदेव परशब्दः। तदेव पृपालनपूर्णयोः इत्यनेन अच् प्रत्ययं कृत्वा तदेव बोधं पूरयतीति बोधपरः अपि भवितुमर्हति। यतः परशब्दं यदि वयं पश्यामः तत्र मूलधातुः पृपालनपूर्णयोः, पालनार्थकोऽपि अस्ति पूर्णार्थकोऽपि अस्ति। अतः अस्तु बोधनपरः महोदय। नाम बोधं, बोधनम् अथवा बोधकं, बोधनं पूरयति नाम तादृशम् अर्थम् आनीय तत्र पूर्णतां नयति इत्यपि अर्थः तत्र अवगन्तव्यः महोदय। अस्तु महोदय, अस्तु हम्म, अस्तु महोदय, तथा। धन्यवादः महोदय। हा, तर्हि किं वयं मङ्गलाचरणं कुर्मः? अस्तु। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीरा सश्रिये चामृताय च। भवन्तः अद्यापि एतां कक्षां प्रति स्वकीयम् अमूल्यं समयं स्वीकृत्य आगताः, तदर्थं सर्वेभ्यः मुहुर्मुहुः धन्यवादाः। अग्रिमरविवासरे अग्रिमं श्लोकमादाय पुनरुपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः। श्रोतृभ्यः किञ्च अनेनैव अस्मत्क्रमे अमरकोशः इत्याख्यस्य प्रथमकाण्डस्य स्वर्गवर्गस्य अष्टम एष पाठः सम्पन्नतां गच्छति। पुनः नमः। नमस्ते नमस्ते, महोदय, धन्यवादः। धन्यवाद।